ॐ गं गणपतये नमः। प्रणम्य शिरसा देवं गौरीपुत्रविनायकं भक्त्या वा संस्मरे नित्य मायुषकामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लंबोदरं पंचमं च षष्ठं विक्रमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशे स्थानि नामानि त्रिसन्ध्यं यः पठेत् नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम् विद्यार्थं लभते विद्यां धनार्थं लभते धनम् पुत्रार्थं लभते पुत्रान् मोक्षार्थं लभते गतिम् जपेत गणपति स्तोत्रं षड्भिर्मासः फलं लभेत् संवत्सरेण सिद्धं च लभते त्रादसंशयः अष्टोभ्यो ब्राह्मणभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ओम श्री नारद पुराणे संकटनाशन नाम्ना गणेश स्तोत्रम् गणपति देवार्पणमस्तु।